ॐ श्री सारस्यै नमः। ॐ श्री सारस्यै नमः। ॐ श्री सारस्यै नमः। ॐ श्री सारस्यै नमः। श्रीर्लक्ष्मी कल्याणी कमला कमलालया पद्मा मामकचेतः सद्मनि हृत्पद्मे वसतु विष्णुना साकं तत्स्दोहं तत्स्दों श्रीमिति पदैश्चतुर्भिश्चतुरागमयी चतुर्मुखस्तुता मह्यामिन्दिरेष्टं प्रयच्छतु सच्चित्सुखा त्रयीमूर्ति सर्वपुण्यफलात्मिका सर्वे समहिषी मह्यामिन्दिरेष्टं प्रयच्छतु विद्या वेदान्त सिद्धान्त विवेचन विचारज विष्णुस्वरूपिणी मह्यमिन्दिरेष्टं प्रयच्छतु तुरीयाद्वैतविज्ञानसिद्धि सत्तास्वरूपिणी सर्वतत्त्वमयी मह्यामिन्दिरेष्टं प्रयच्छतु वरदा भयदाम्बोजधरा पाणिचतुष्टया वागीसजननी मह्यमिन्दिरेष्टं प्रयच्छतु रेचकैः पूरकैः पूर्णकुम्भकैः पूतदेहिभिः मुनिभिर्भावितां मह्यमिन्दिरेष्टं प्रयच्छतु नित्यक्षरमुपासन्तो यत्प्रसादेन सन्ततिं कुलस्य प्रापुर्युर्माह्यमिन्दिरेष्टं प्रयच्छतु यन्त्रमन्त्रक्रिया सिद्धिरूप सर्वसुखात्मिका यजनादिमयी मह्यमिन्दिरेष्टं प्रयच्छतु भगवत्यच्युते विष्णावनन्ते नित्यवासिनी भगवत्यमला मह्यमिन्दिरेष्टं प्रयच्छतु गोविप्रवेद सूर्याग्नि गङ्गा बिल्वसुवर्णगा सालग्राममयी मह्यमिन्दिरेष्टं प्रयच्छतु देवता देवतानां च क्षीरसागरसम्भव कल्याणी भार्गवी मह्यमिन्दिरेष्टं प्रयच्छतु भक्तियो वचसा नित्यं सत्यमेव न चानृतं तस्मिन् या रमते मह्यमिन्दिरेष्टं प्रयच्छतु स्यामन्तकादिमणयो यत्प्रसादांसकांसकाः अनन्त विभवा मह्यमिन्दिरेष्टं प्रयच्छतु धीराणां व्यासवाल्मीकिपूर्वाणां वाचकं तपः यत्प्राप्तिफलकं मह्यमिन्दिरेष्टं प्रयच्छतु महासुभावैर्मुनिभिः महाभागैस्तपस्विभिः आराध्या प्रार्थिता मह्यमिन्दिरेष्टं प्रयच्छतु हिमाचलसुता वाणी सख्य सौभाग्यलक्षणा या मूलप्रकृतिर्मह्यमिन्दिरेष्टं प्रयच्छतु धिया भक्त्या भिया वाचा तपः शौचक्रियार्जवैः सद्भिः समर्चिता मह्यमिन्दिरेष्टं प्रयच्छतु योगेन कर्मणा भक्त्या श्रद्धाया श्रीसमाप्यते। सत्यशौचपर्यैर्मा सत्यशौचपरैर्मह्यमिन्दिरेष्टं प्रयच्छतु। योगक्षेमौ सुखादीनां पुण्यजानां निजार्दिने ददाति दयया मह्यमिन्दिरेष्टं प्रयच्छतु। न शरीराणि चेतांसि करणानि सुखानि च यदधीनानि सा मह्यमिन्दिरेष्टं प्रयच्छतु। प्रज्ञामायुर्बलं वित्तं प्रजमारोग्यमीसितं मीसतां यशः पुण्यसुखं मह्यमिन्दिरेष्टं प्रयच्छतु। चोरारिव्यालरोगार्न ग्रहापीडा निवारिणी अनीतिरभयं मह्यमिन्दिरेष्टं प्रयच्छतु। दयामाश्रितवात्सल्यं दाक्षिण्यं सत्यशीलतां नित्यं यावहते मह्यमिन्दिरेष्टं प्रयच्छतु। या देव्या व्याजकरुणा या जगज्जननी रमा स्वतन्त्रशक्तिर्या मह्यमिन्दिरेष्टं प्रयच्छतु। ब्रह्मण्यसुब्रह्मण्योक्तां गायत्र्याक्षरा संहिताम् इष्टसिद्धिर्भवेन्नित्यं पठतामिन्दिरा स्तुतिम्। इति श्रीलक्ष्मी गायत्री मन्त्र स्तुतिः समाप्तः। ॐ नमो भगवते वासुदेवाय नमः।